ईपीजी पाठशालायां भवतां भवतीनां च स्वागतम्। मम नाम रामराज उपाध्यायः। श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य पौरोहित्य विभागे उपाचार्योऽस्मि। अथर्ववेदः इति विषयम् अधिकृत्य अहमत्र समुपस्थितोऽस्मि। अस्मिन् अथर्ववेदस्य परिचयः तथा च अथर्ववेदस्य महत्त्वम् अनेन प्रकारेण एतेषां सर्वेषां विषयाणाम् उपरि अत्र व्याख्यानं भविष्यति। आदौ प्रस्तावना प्रस्तूयते। तत्रादौ ब्रह्म परम्परया प्राप्तं वेदं मन्दमतीन् मनुष्यान् विचिन्त्य तत्कृपया चतुर्धा ऋक्यजुषामथर्वाख्यांश्चतुरो वेदान् पैलवैशम्पायन जैमिनी सुमन्तुभ्यः क्रमादुपदिदेशः इति यजुर्वेद भाष्ये लिखितम् अस्ति। इत्यनेन वचनेन अथर्ववेदः चतुर्थो वेदः अस्ति। अस्य वेदस्य आचार्याः सन्ति सुमन्तु महोदयाः। यज्ञीय परम्परायां होता अधवर्जु उदगाता ब्रह्मा इति चतुर्षु ऋत्विजगणेषु ब्रह्मा नाम्नः ऋत्विक् अथर्ववेदस्य ज्ञाता अस्ति। अतः यज्ञीय परम्परायाः निर्वहणे अथर्ववेदस्य योगदानम् अतीव महत्त्वपूर्णं प्रतिभाति। कार्याणां विभागे ब्रह्मा स्वकीये आसने उपविश्य यज्ञे विघ्नानाम् उपस्थितिर्मा भवेत् एतदर्थं तत्सम्बन्धी मंत्राणां जपं करोति। अथर्वस्य परिभाषा। अथर्व शब्दस्य द्विधा व्याख्या निरुक्ते गोपथ ब्राह्मणे च प्राप्यते। अथर्व शब्दस्यार्थः गतिहीनता विद्यते अर्थात स्थिरता विद्यते। अथर्ववेदस्य परिभाषा। निरुक्तस्यानुसारेण अथर्व शब्दः मूलरूपेण थर्व धातोः विनिर्मितमस्ति। थर्व शब्दस्यार्थः गतिः चेष्टा वा विद्यते। अस्याधारोपरि अथर्वः अर्थात न थर्वः अर्थात न गतिः अर्थात स्थिरता विद्यते। शाब्दिकोऽर्थः प्रतिभाति यस्मिन् वेदे चित्तवृत्तीनां निरोधस्य ज्ञानं भवेत् तस्य वेदस्य नाम अथर्ववेदः अस्ति। गोपथ ब्राह्मणे एवम् अपि प्राप्यते थर्वकौटिल्ये धातुद्वारा अथर्वस्य निष्पत्तिर्भवति। एतादृशः मनः यत्र हिंसावृत्तिशून्यो भवेत्। मूलरूपेणाथर्वं शब्दस्यार्थः अग्न्युद्बोधकपुरोहितः। प्राचीने काले पुरोहितानां कृते अस्य शब्दस्य प्रयोगो अभवत्। अथर्वं शब्दस्यार्थः अग्निपूजकोऽपि भवति। अग्निपूजकस्य तात्पर्यं हवनार्थम् अग्निपूजनेन अस्ति। देवानां कृते हविर्प्रदाता अग्निः विद्यते। अथर्ववेदस्य परनाम अथर्वाङ्गिरसवेदः अपि अस्ति। प्रागैतिहासिके काले आङ्गिरस् नाम्नः अग्नेः पुरोहितः आसीत्। ब्लूमफील्ड महोदयानुसारेण अथर्वन् आङ्गिरस् इत्युभयोः शब्दयोः प्रयोगः अभिचारपूर्वकं क्रियमाणां चामत्कारिकीं क्रियायां भवति। गोपथ ब्राह्मणानुसारेण अथर्ववेदस्य नाम भृग्वङ्गिरो वेदः अस्ति। जयन्तभट्टमहोदयाः न्यायमञ्जर्याम् अथर्ववेदं प्रथमो वेदः मन्यन्ते। अथर्ववेदस्य नामानि
अथर्ववेदे विविधानां ऋषीणां दृष्टमन्त्राः प्राप्यन्ते। अनेन कारणेन अथर्ववेदस्य विविधानि नामानि सन्ति। अत्र कतिपयानां नाम्नाम् अनुवर्णनं क्रियते। क अथर्ववेदः। अथर्वऋषेरयं वेदः अथर्ववेदः। अस्मिन् वेदे अथर्वऋषिणा दृष्टमन्त्राणां संख्या तेषां वंशजैश्च दृष्टमन्त्राणां संख्या बहुशः। एतस्मात् कारणात् अस्य वेदस्य नाम अथर्ववेदः अस्ति। एतादृशाणां मन्त्राणां संख्या 2,717 ख आङ्गिरसवेदः। अथर्ववेदस्य ब्राह्मणम् अस्ति गोपथब्राह्मणम्। गोपथब्राह्मणे प्राप्यते अंगिरा ऋषिणा सह तस्य वंशजैः दर्शिताः मन्त्राः अथर्ववेदे प्राप्यन्ते। एतस्मात् कारणात् अस्य वेदस्य नाम आङ्गिरसवेदः अस्ति। अथर्ववेदे एतादृशाणां मन्त्राणां संख्या 20,400 सन्ति। ग अथर्वाङ्गिरसवेदः। अथर्ववेदस्य पुरातनं नाम अथर्वाङ्गिरसवेदः आसीत्। अथर्वाङ्गिरा ऋषयोः तयोः वंशजयोश्च दृष्टमन्त्राणां संकलनं प्राप्यते। एतदर्थम् अस्य वेदस्य नाम अथर्वाङ्गिरसवेदः अस्ति। अथर्ववेदेऽपि अस्य नाम्नः उल्लेखः प्राप्यते। द्वयोर्षयोः संयुक्तं स्वरूपम् अनयोः नाम्नोः घ ब्रह्मवेदः। अथर्ववेदस्य प्राक्तनं नाम विद्यते ब्रह्मवेदः। अथर्ववेदे अस्य नाम ब्रह्मवेद अस्ति। गोपथब्राह्मणेऽपि अस्य वेदस्य नाम ब्रह्मवेद अस्ति। अथर्ववेदे ब्रह्मणा दृष्टमन्त्राणां संख्या 63,800 विद्यन्ते। ङ भृगुअङ्गिरो वेदः। गोपथब्राह्मणे अथर्ववेदस्य संज्ञा भृगुअङ्गिरो वेदो अपि अस्ति। भृगुअङ्गिराभ्यां तस्य वंशजैश्च दृष्टमन्त्राणां संख्या 48,500 विद्यन्ते। क्षत्रवेदः। शतपथब्राह्मणे अथर्ववेदः क्षत्रवेदः कथ्यते। यतो हि यस्मिन् राज्ञानां क्षत्रियाणां च कर्तव्यं विशिष्टरूपेण वर्णिताः सन्ति। छ वैषज्यवेदः। अथर्ववेदे वैषज्यविषयाणां यथा चिकित्साविधानानाम् औषधिनिर्माणविधानानाम् औषधिग्रहणविधानानाम् आयुर्वेदादिविषयाणां च बहुविधं वर्णनं कारणेनानेन वैषज्यवेदः इति कथ्यते। अथर्ववेदे भेषजा संज्ञा ज्ञायते। ज छन्दोवेदः। अथर्ववेदस्य प्राक्तननाम छन्दोवेद अस्ति। छन्दस् इति नाम्ना ऋग्वेदे यजुर्वेदे चास्य वर्णनम् अस्ति। ऋचः सामानि छन्दांसि यजुषा सह इत्युक्त्वा अथर्ववेदे प्राप्यते। अस्यापरनाम छन्दः प्रधानवेदः अस्ति। अर्थात् अस्मिन् वेदे छन्दानां बाहुल्यं दृश्यन्ते। झ महीवेदः। अथर्ववेदस्यापरनाम महीवेदः अस्ति। मही शब्दस्यार्थः महती अस्ति। अस्मिन् वेदे महती विद्यायाः उपदेशः अस्ति। सम्भवतः कारणेनास्य वेदस्य नाम महीवेदः अस्ति। अथर्ववेदस्य महत्त्वम्।
मानव जीवने अथर्ववेदस्य महत्त्वं बहुविधम् अस्ति। अत्र वैदिक दर्शनेषु पुष्टप्रमाणानां प्राप्तिः अथर्ववेदेन भवति। विद्वांसो वदन्ति आरण्यकेषु उपनिषत्सु वा यानि दार्शनिकचिन्तनानि विचाराणि वा विद्यन्ते तत्सर्वम् अथर्ववेदस्य सुविकसितं स्वरूपम् अस्ति। वैदिककाले जीवनं कथम् आसीदित्युत्तरे अथर्ववेदस्य ज्ञानं चतुर्षु वेदेषु सर्वाधिकम् उपादेयम् अस्ति। वैदिककालीन सभ्यतायाः संस्कृतेश्च यावत् विशदं वर्णनम् अथर्ववेदे विद्यन्ते तावद् अन्यत्र न प्राप्यते। अथर्ववेदे तात्कालिकी मान्यतानां, प्रथानाम्, अंधविश्वासानाम्, अरिष्टनिवारकोपायानां, शकुनादिविचाराणां, विविधाद्यौषधीनां, वशीकरणाद्यभिचाराणां, विविधानां मणीनां, रत्नेत्यादीनां च विशदं वर्णनं प्राप्यन्ते। अर्थात् सर्वेषां जनानां कृते अस्मिन् स्थानानि सन्ति। अथर्वभाष्यभूमिकायां सायणेन उक्तम् अस्ति येहि कामुष्मिक फलं चतुर्थं व्याचिकीर्षति। कुत्रापि केवलम् आध्यात्मिकं वर्णनं प्राप्यते, कुत्रापि पारलौकिकं वर्णनं प्राप्यते, तथा कुत्रापि इहलौकिकं विषयं प्राप्यते। परञ्च अथर्ववेदे सर्वे विषयाः प्राप्यन्ते। जयन्तभट्टमहोदयेन तु न्यायमञ्जर्यां सर्वोत्कृष्टं वेदम् अथर्ववेदम् इति उक्तम्। यज्ञस्य द्विधा पक्षं समुपस्थापयन्ति विद्वांसः, वाचिकं मानसिकं च। त्रयाणां ऋक्यजुषाम्नां च वेदानां स्थानं वाचिकम् अस्ति। अथर्ववेदस्य स्थानं मानसिकम् अस्ति। अथर्ववेदे महत्वपूर्णानां सूक्तानां दिग्दर्शनं भवति। माता भूमिः, पुत्रोऽहं पृथिव्याः इत्यादिभिः सम्पूर्णं विश्वम् एकनीडं भवति। अत्र देशादिभेदः नास्ति। मातृभूमेः रक्षणस्यालौकिकं सूत्रं वयं तुभ्यं बलिहृतः स्याम अथर्ववेदः प्रस्तौति। अथर्ववेदस्य मानवजीवने अतीव महत्वम् अस्ति। अथर्ववेदस्य शाखा नवधाथर्वणो वेदः इति पतञ्जलिना महाभाष्ये प्रतिपादितम्। अत्र नवधा इत्युक्ते नवशाखायुक्तः वेदः अथर्ववेदः अस्ति। आथर्वणपरिशिष्टस्य चरणव्यूहे नवशाखाः प्राप्यन्ते। पैप्पलादाः, स्तौदाः, मौदाः, शानकीयाः, जाजलाः, जलदाः, ब्रह्मवदाः, देवदर्शाः, चारणवैद्याश्च। वैदिक साहित्यस्य इतिहासे अस्य ग्रन्थस्य मूललेखकाः भगवद्दत्तमहोदयाः स्वकीये ग्रन्थे अथर्ववेदस्य शाखानां नामानि लिखितानि सन्ति। परञ्च तत्र विविधानां मतानाम् अनुसारेण नवसु शाखासु भेदाः दृश्यन्ते। यथा चरणव्यूहपाठानाम् अनुसारेण पिप्पलाः, शौनकाः, दामोदाः, तोत्तायनाः, जाबालाः, कुनखी, ब्रह्मपलासाः, देवदर्शी, चारणविद्या च। अत्र उपर्युक्तासु नवशाखास्विमाः भिन्नाः दृश्यन्ते। यथा अस्मिन् स्तौदा, तोतायनाः, कुनखी, ब्रह्मपलासा इत्यादयः नूतना शाखाः सन्ति। अर्थादिमाः चतस्रः शाखाः
भिन्नाः सन्ति। तथैव द्वितीये चरणव्यूहे पैप्पलाः दान्ताः प्रदान्ताः स्तौताः औताः ब्रह्मदापलासारः शौनकी देवदर्शी चारणविद्या चेति सन्ति। अत्रापि दान्ताः प्रदान्ताः स्तौताः औताः इत्यादयः भिन्नाः सन्ति। प्रपञ्च हृदये आथर्वणिकाः शाखाः पैप्पलाद योद तोद मोद दायढ ब्रह्मवद शौनक आंगिरस देवर्षि शाखाः सन्ति। एवं प्रतीयते सर्वत्र किंचित् भेदाः सन्ति एव। अतः वक्तुं शक्यते अथर्ववेदस्य शाखाः विषये मतवैभिन्यम् अस्ति। द्विधा प्रचलिताः शाखाः सन्ति यथा शौनकीया शाखा। इदानीम् अथर्ववेदस्यं शाखा प्रचलिता अस्ति। राइट्स् महोदयाः विटनी महोदयाश्चास्याः शाखायाः प्रकाशनं 55-उत्तराष्टादशशततमे वर्षे कृतवन्तौ। अस्मिन् 20 काण्डानि 30-उत्तर-700 सूक्तानि 6,000 मंत्राश्च सन्ति। विंटरनीट्ज महोदयानुसारेण अथर्ववेदे 20 काण्डानि 31-उत्तर-700 सूक्तानि 87-उत्तर-900 मंत्राः सन्ति। अस्मिन् सर्वतोऽधिकानि 3 काण्डानि सन्ति। 20तमं काण्डं 6ठं काण्डं 29तमं काण्डं च। अस्मिन् 20तमे काण्डे 58-उत्तर-900 मंत्राः सन्ति। 6ठे काण्डे 54-उत्तर-400 मंत्राः सन्ति। तथा च 29तमे काण्डे 53-उत्तर-400 मंत्राः सन्ति। अथर्ववेदस्य 17मं काण्डम् अतीव लघुकायम् अस्ति। अस्मिन् 30 मंत्रा एव सन्ति। अथर्ववेदे ऋग्वेदस्य 1200 मंत्राः गृहीताः सन्ति। पैप्पलाद शाखा। अस्याः शाखायाः प्रचलिता संहिता पैप्पलाद संहिता अस्ति। स्कंदपुराणस्य नागरखण्डस्यानुसारेण पैप्पलादः महान् ऋषिः आसीत्। अस्य ऋषेः पार्श्वे भरद्वाजादय ऋषयः ज्ञानार्थं गतवन्तः आसन्। अनेन एवम् अनुमीयते पिप्पलादः महर्षिः आसीत्। शारदालिप्याम् आबद्ध पैप्पलाद संहिता काश्मीरे आसीत्। तत्कालीन महाराज्ञः श्रीरणवीरसिंहः रूडल्फ राथ महोदयस्य पार्श्वम् आगतः। रूडल्फ राथ महोदयाः तस्मिन् काले अध्यापकाः आसन्। 65-उत्तराष्टादशशततमे ख्रीष्टाब्दे अस्य वेदस्य उपरि एको निबन्धः प्रकाशितः। कपिलद्विवेदी महोदयानुसारेण पाण्डुलिपेराधारोपरि प्रोफेसर ब्लूमफील्ड महोदयेन 1919तमे ईस्वीये वर्षे आङ्ग्लानुवाद पूर्वकं प्रकाशितम्। पंडित भगवत दत्त महोदयाः वदन्ति अस्य वेदस्य एका प्रति पूना इत्याख्यस्य भाण्डारकर इंस्टिट्यूट पार्श्वे सुरक्षितम् अस्ति। इयं संहिता अपूर्णा प्राप्यते। महाभाष्यानुसारेण अथर्ववेदस्य प्रथमो मन्त्रः सन्नो देवीरभीष्टयः अस्ति।
शौनकीय संहितायाम् अयं मंत्रः प्रथम सूक्तस्य षष्ठानुवाकस्य प्रथमो मंत्र अस्ति। पैप्पलाद संहितायाः प्रथमो मंत्रः सन्नो देवीरभीष्टय अस्ति। एवं प्रतीयते पतंजलि महोदयस्य काले पैप्पलाद संहितायाः प्रचलनम् आसीत्। याज्ञिक पद्धतिष्वपि यज्ञमण्डपस्य उत्तरे दिग्विभागे उत्तरद्वारस्य वेदः अथर्ववेदः अस्ति। यज्ञीय प्रक्रियायां यथाक्रमानुसारेण सर्वेषु द्वारेषु तत्तत्सम्बन्धितानां वेदमन्त्राणां पाठो भवति। पूर्वे द्वारे अग्निमीले पुरोहितं यज्ञस्य देवं ऋत्विजं होतारं रत्नधातमम् इति ऋग्वेदस्य प्रथममन्त्रस्य उच्चारणं क्रियते। दक्षिणे द्वारे इखेतोर्जेत्वावायवस्थ देवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमज्ञा इंद्राय भागं प्रजावती रणमीमा अयक्ष्मामावस्तेन ईशतमाघसगोषो ध्रुवा अस्मिन् गोपतौ स्यात् बहवीर्यजमानस्य पशून् पाहि इति उच्चार्यते। पश्चिमे द्वारे अग्नयाया हि बीतये गृणानो हव्यदातये निहोता सतसि बर्हिषि इत्यस्य सामवेदस्य प्रथममन्त्रस्य पाठः क्रियते। उत्तरे द्वारे अथर्ववेदस्य सन्नो देवीरभीष्टयः आपो भवन्तु पीतये संजोरभिश्रमन्तु नः इत्यस्य प्रथममन्त्रस्य पाठः क्रियते। अनेनैवं प्रतीयते सन्नो देवी अथर्ववेदस्य प्रथमो मंत्रः अस्ति। अथर्ववेदस्योपवेदः। गोपथ ब्राह्मणे पंचोपवेदानां ज्ञानं प्राप्यते अथर्ववेदस्य। पंचवेदान् निरमिमीत सर्पवेदं, पिशाचवेदं, असुरवेदं, इतिहासवेदं, पुराणवेदञ्च। सर्वेषाम् उपवेदाख्यानां सहेतुकं नामाङ्कनम् अत्र दृश्यते। यथा अस्मिन् सर्पाणां भेदाः, सर्पविच्चिकित्सेत्यादीनां विधीनामनुवर्णनम् अस्ति। एतदर्थम् अस्योपनाम सर्पवेदः वक्तुं शक्यते। राक्षसादि पिशाचादीनां विविधचेष्टादीनाम् अनुवर्णनम् अत्र प्राप्यते। एतदर्थम् अस्योपनाम सर्पवेदः प्राप्यते। एतदर्थम् अस्योपवेदस्य नाम पिशाचवेदोऽपि विद्वद्भिः उक्तम्। अथर्ववेदस्योपवेदस्य नाम असुरवेदो अपि अस्ति। असुराणां संज्ञा यातुधाना अस्ति। यातु अर्थात यौतु कार्ये विश्वसन्ति एतैः अथर्ववेदम् अस्य वेदस्योपनाम असुरवेद अस्ति। अस्योपवेद इतिहासवेदो अपि अस्ति। अस्मिन् वेदे राज्ञानां राजवंशजानां च विविधैतिह्यानां वर्णनम् अस्ति। एतस्मात् कारणात् अस्य अथर्ववेदस्य नाम इतिहासवेदः अपि अस्ति। अस्य वेदस्योपवेदस्य नाम पुराणवेदो विद्यते। यतो हि यस्मिन् पुराणादि विषयाणाम् अनुवर्णनं प्राप्यते। अत्र मनवन्तराणाम् अनुवर्णनं, राज्ञानां जीवनचरितानामपि वर्णनं प्राप्यते। शतपथ ब्राह्मणे पंचोपवेदानां नामानि प्राप्यन्ते। सर्पविद्यावेदः, देवजनविद्यावेदः, मायावेदः, इतिहासो वेदः, पुराणवेदश्च। मायावेदे एव शिल्पादिज्ञानानां प्राप्तिः अस्ति। अथर्ववेदस्य प्रतिपाद्यः।
अथर्ववेदस्य प्रतिपाद्यानाम् अवबोधनार्थं द्विधा विभजनं दृश्यते, रचनाक्रम दृष्ट्या वर्ण विषय दृष्ट्या च। रचनाक्रम दृष्ट्या चतुर्धा विभाजनं प्राप्यते, यथा प्रथम द्वितीय तृतीय चतुर्थ विभागेषु च। प्रथमे भागे प्रथमतः सप्तकाण्डं यावत् लघु लघु सूक्तानि सन्ति। प्रथम काण्डस्य प्रतिसूक्तेषु चत्वारो मन्त्राः सन्ति। द्वितीय काण्डस्य प्रतिसूक्तेषु पञ्च पञ्च मन्त्राः सन्ति। तृतीये काण्डे षट् षट् मन्त्राः सन्ति। चतुर्थे काण्डे सप्त सप्त मन्त्राः सन्ति। पंचमे काण्डे अष्टतः अष्टादशं यावत् मन्त्राः प्राप्यन्ते। षष्ठे काण्डे द्विचत्वारिंशदुत्तरशतं सूक्तानि सन्ति। प्रतिसूक्तेषु त्रयः त्रयः मन्त्राः दृश्यन्ते। सप्तमे काण्डे अष्टादशोत्तरशतं सूक्तानि सन्ति। द्वितीये भागे अष्टकाण्डतः द्वादशकाण्डं यावत् वर्णनम् अस्ति। अस्मिन् बृहत् सूक्तानि सन्ति। तृतीये भागे त्रयोदशतः अष्टादशकाण्डं यावत् विषयाः वर्णिताः सन्ति। त्रयोदशे काण्डे आध्यात्मविषयकचिन्तनीय विषयाणाम् अनुवर्णनम् अस्ति। चतुर्दशे काण्डे द्वे बृहद् सूक्ते स्तः, यस्मिन् विवाह संस्कार संबंधितानां विषयाणां वर्णनं प्राप्यते। पंचदशे काण्डे व्रात्यानां यज्ञीय संपद विधानानाम् अनुवर्णनं प्राप्यते। व्रात्यानां विषये याज्ञवल्क्य स्मृतौ आचाराध्यायस्य ब्रह्मचर्य प्रकरणे प्राप्यते। आषोडशाद् आद्वाविंशात् चतुर्विंशात् च वत्सरात् ब्रह्मक्षत्रविशाङ्कालः औपनायनिकः परः अत ऊर्ध्वं पतन्ते ते सर्वधर्म बहिष्कृताः सावित्री पतिता व्रात्याः व्रात्यस्तोमादरिते कृतोः। सारांशतया व्रात्यानां संस्कारे अधिकारो नास्ति, यतो हि ते पतित सावित्रिकाः भवन्ति। क्रतुसम्पादनानन्तरमेव व्रात्यानाम् अधिकारः संस्कारे भवति। तादृशानां क्रतूनां वर्णनम् अथर्ववेदस्यास्मिन् काण्डे दृश्यते। षोडशे काण्डे दुःस्वप्ननाशकाः मन्त्राः प्राप्यन्ते। सप्तदशे काण्डे सम्मोहनमन्त्राणाम् अनुवर्णनम् अस्ति। अष्टादशे काण्डे अन्त्येष्टिप्रक्रियासम्बन्धिताः मन्त्राः पितृमेधादिसम्बन्धिताश्च मन्त्राः वर्णिताः सन्ति। चतुर्थे भागे एकोनविंशतिकाण्डतः विंशतिर्काण्डपर्यन्तं भैषच्यादिराष्ट्रवृद्धिविषयादीनाम् अनुवर्णनम् अस्ति। अथर्ववेदे विविधाः विषयाः अथर्ववेदे विविधाः विषयाः वर्णिताः सन्ति। सर्वेषां विषयाणां वर्णनं न कर्तुं शक्यते, परञ्चावश्यकानां विषयाणां विवेचनम् इत्थम् अस्ति। दार्शनिकं वर्णनं दार्शनिकानां विषयाणां वर्णनम् अथर्ववेदे प्रभूतमात्रायां प्राप्यन्ते। तत्र विराट ब्रह्मणः स्वरूपम् अष्टम काण्डस्य नवमे दशमे एकादशे च सूक्ते विविधतया वर्णितम् अस्ति। ब्रह्म माया इत्याख्योर्मध्ये को भेदः वाक्तत्वादीनां निरूपणं दशम काण्डस्याष्टमे सूक्ते द्वितीय काण्डस्य प्रथमे सूक्ते च विवृतम् अस्ति। एकेश्वरवाद इत्यादीनां वर्णनं त्रयोदशे काण्डे चतुर्थे सूक्ते प्राप्यते। जीवात्मा प्रकृति पूर्वजन्म स्वप्न विज्ञानादीनां विषयाः काण्डेषु प्राप्यन्ते। राजनीतिक वर्णनं राष्ट्रस्य परिभाषा, राष्ट्रीय समानाधिकारः, राष्ट्रीय ऐक्यते इत्यादि विषयाणां वर्णनं द्वादशे काण्डे त्रयोदशे काण्डे तृतीये काण्डे च प्राप्यन्ते।
द्वादशकाण्डस्य प्रथमसूक्तस्य सप्तमे मंत्रे देशरक्षासम्बन्धिनो विषयाः प्राप्यन्ते। राज्ञस्य कर्तव्यस्य वर्णनं चतुर्थकाण्डस्य अष्टमसूक्तस्य द्वितीये मंत्रे प्राप्यते। मित्रराष्ट्रस्य विषये विवेचनं षष्ठकाण्डस्य 88तमे सूक्ते प्राप्यते। ग्राम पंचायतादि व्यवस्था चतुर्थकाण्डस्य सप्तमसूक्तस्य पंचमे मंत्रे प्राप्यते। अनेन प्रकारेण प्रजातन्त्रं सर्वसम्मत्या राज्ञ निर्वाचनं राज्याभिषेकः संसदः स्वरूपं राजकोषवृद्ध्यर्थं साधनानि न्यायं दण्डविधानं च सैनिकाः सेनापतयश्च एते सर्वे विषयाः विविधेषु काण्डेषु वर्णिताः सन्ति। सामाजिक वर्णनं ब्रह्मचारिणां कर्तव्यः पंचमे काण्डे स्त्रीणाम् अधिकारः, 20तमे काण्डे यौतुकादि विषयाः, द्वितीये काण्डे वस्त्राणां विषयकोपाख्यानं, 14 काण्डे स्वर्णाभूषणादि विषयकं ज्ञानं, 5मे काण्डे शालानिर्माणादि ज्ञानं, 3 काण्डे संगीत नृत्यादीनां च ज्ञानं, 6 काण्डे वर्णिताः सन्ति। आर्थिकं वर्णनं कृषि संबंधी विषयानाम् अनुवर्णनं 3 काण्डे, उर्वरकादि प्रक्षेपण विषयकं ज्ञानम् अपि च 3 काण्डे प्राप्यन्ते। सागरे व्यापारादि प्रणाली 17 काण्डे निर्धारितमस्ति। मणिरत्न सुवर्णादि धातूनां ज्ञानं, मुद्रा इत्यादि विषयकं ज्ञानं 4थे 5मे च काण्डे लिखितम् अस्ति। आयुर्वेद वर्णनं शरीरस्याङ्गानामनुवर्णनं 2 काण्डस्य 33तमस्य सूक्तस्य प्रथमतः सप्तमन्त्रपर्यन्तं प्राप्यन्ते। रोगाणां नामानि जलचिकित्सा, ज्वरयक्षमा, खांसी, कुष्ठ, हृदरोगादि चिकित्सा व्यवस्था प्रथम काण्डस्य 12 सूक्ते प्राप्यन्ते। सूर्यरश्मिभिः चिकित्सा, हस्तस्पर्श चिकित्सेत्यादीनां विषयाणां वर्णनम् अथर्ववेदस्य विविधेषु काण्डेषु प्राप्यन्ते। शिक्षणं विज्ञानं च शिक्षणं, शिक्षणप्रविधिः, शिक्षकः, ज्योतिषं, नक्षत्रं, रसायनविज्ञानं, वनस्पतिविज्ञानं, वायुमार्गेणागमनं च सूर्यरश्मिभिः ऊर्जोत्पादनं, सौर ऊर्जा, वातानुकूलितं भवनं, सागरयानं, मरुतादि विषयकं ज्ञानं, वनस्पति विज्ञानं च सर्वं विविधेषु काण्डेषु गदिताः सन्ति। अनेन प्रकारेण बहुविधाः विषयाः अथर्ववेदे प्रतिपादिताः सन्ति। एतेषां विषयाणाम् अध्ययनं सर्वेषां कृते अत्यन्तं महत्त्वपूर्णम् अस्ति इति उक्त्वा अहं विरमामि। धन्यवादः।